ॐ गणानान्त्वा गणपतिगम् अवामहे कविं कवीनामुपवश्रवस्त्रमं ज्येष्ठराजं ब्रह्मणान् ब्रह्मणस्पत आनुशृण्णोति विस्सेदसादनम् ॐ महागणाधिपतये नमः ॐ सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपा ॐ सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यजुजुषाङ्गुलम् पुरुष एवेदगम् सर्वम् यद्भूचमच्च भव्यमुतामृतत्तशेषानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायिङ्गश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतम् दिविः त्रिपादूर्ध उद्भवेत्पुरुषः पादो स्नेहाभुवत्पुनः ततोजग्रामत्साशनानशने अपि तस्माद्विराडजायत विराजो आदिपुरुषः स जातो अद्य रेचित पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तो अस्यासि राज्यम् ग्रीष्म इद्म शरद्दिभिः सप्तस्यासान् परिध्य त्रिसप्तसमिदः कृताः देवा यद्यज्ञम् तन्मानः अबुद्धन् पुरुषम् पशन्तम् यज्ञम् वर्ष प्रोक्षन् पुरुषम् जातमग्रदः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माज्जत्सवृतः रुचत्सामानि जिज्ञरे छन्दागंसि जिज्ञरे तस्मात् यजुस्तस्मादजायत तस्मादुश्च अजायन्त एके चापाचापयादः आतपतियो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः ऋषिब्राह्मये रुचं ब्राह्मं जनयन्तः देवा अग्रे तदुब्रवन् यस्तैवं ब्राह्मणो विद्या सत्यदेवा असन्वशे व्रीष्यते लक्ष्मीशपोत्नो आहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनीषाण आमं मनीषाण सर्वं मनीषाण त्वच्यं योरावृणीमहे गातुं यज्ञाया गातुं यज्ञपतये दैवी स्वस्तिरोऽस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिघातु वेषं शं नो अस्तु द्विपदे शञ्चतुष्टदे ॐ शान्तिश्शान्तिश्शान्तिः ॐ नमो भगवते रुद्राय ॐ नमो भगवते रुद्राय ॐ नमो भगवते रुद्राय नमस्ते ॐ शम्भवे नमः विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः अस्य श्री प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दा शक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वम् ऋग्वेदस्वरूपम् श्रीमहाकाली प्रीत्यर्थे सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः ॐ खड्गम् चक्रगदेषु चापपरिघान् शूलम् भुशुण्डीम् शिरः शङ्खम् सन्दधतीम् सकरैस्त्रिनजनाम् सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमास्य पाददशकाम् सेवे महाकालिकाम् यामस्तौ स्वपिते हरौ कमलजो हन्तुम् मथुम् कैटभम् ॐ नमश्चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णिस्सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामयतदुत्पत्तिम् विस्तरात् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयोरवेः स्वारोचिषेऽन्तरे पूर्वम् चैत्रवंशसमुद्भवः
सुरथो नाम राजा भूत् समस्ते क्षितिमण्डले तस्य पालयतस्तं यक् प्रजाः पुत्राणि वौरसानि बभूव शत्रवो भूपाः कोला विध्वंसिनस्तदा तस्य तैरभवत् युद्धमतिप्रबलदण्डिनः न्यूनैरपि स तैर्युद्धे कोला विध्वंसिभिर्जितः ततस्वपुरमायातो निजदेशाधिपो भवत् आक्रान्तस्तमहाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रा विश्वपुरे ततः ततो मृगया याजेन हृतस्वाम्यस्व भूपतिः एकाकीहय मारुह्ये जगामगहनं वनम् स तत्राश्रमभद्राक्षी द्विजवर्यस्य मेधवः प्रशान्तश्वापदाकीर्णं मुनिशिष्योपशोभितम् तस्थौ कञ्चित् सकालं च मुनिना तेन सत्कृतः इतश्चेतश्च विचरंस्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र मम त्वाकृष्टमानसः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तैरसद्वृत्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरो अस्ति सदा मदः मम वैरिवशं जातः कान् भोगानुपलुप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं तेऽद्य कुर्वन्त्यन्यमहीभृताम् असंयग्व्ययशीलैस्तैः कुर्वद्भिस्ततम् व्ययम् सञ्चितस्तोति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्याशे वैश्यमेकं ददर्श सः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेऽत्र कः सशोक इव कस्मात्त्वं दुर्मना इव लक्ष्यसे इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितम् प्रत्युवाच स तं वैश्यः प्रश्रयावनतो नृपम् वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनां कुले पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्द्वारैः पुत्रैरादाय मे धनम् वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वेत्मि पुत्राणां कुशलाकुशलात्मिकाम् प्रवृत्तिं स्वजनानां च दारानां चात्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतम् कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुताः राजोवाच यैर्निरस्तो भवां लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसम् वैश्य उवाच एवमेतत् यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैस्तं त्यज्य विधृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनः मनः किमेतं
नारायणाय समर्पयामि करोमि किं यन्न मनस्तेष्व प्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितौ विप्रतं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिव सत्तमः कृत्वा तु तौ यथा न्यायं यथार्हम् तेन संमिदम् तेषु हार्दी तथाप्यति एवमेष तथाहमस्ते नमः विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः देवाय नमः कान्धस्य मूढतयताभ्याम् गदितो भगवान् कमले क्षणः आवां जहिन यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्त्वा भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जघने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयम् प्रभा नमो प्राच्ये दिशेयाश्देवताय तथाम्रतं ब्रह्म नमो दक्षिणाय दिशेयाश्देवताय दिशेयाश्देवं दिच्चे दिशया उद्वाय दिशेयाय दिशेयाम्रतं ब्रह्म मन्त्राय नमो गङ्गाय नमो ॐभिश्चनमः सन्ध्याय नमः सावित्र्यै नमः गायत्र्यै नमः सरस्वत्यै नमः सरस्वत्यै नमः सर्वाभ्यो नमः देवताभ्यो नमः देवेभ्यो नमः ऋषिभ्यो नमः गुरुभ्यो नमः मातृभ्यो नमः पितृभ्यो नमः आचार्यभ्यो नमः कामोकार्षिर्मन्दिरकार्षिर्मो नमः पृथिव्यापस्तेजो वायुराकाशात् ॐ नमो भगवते वासुदेवाय अगं सदा सर्वभूतानि चरणि स्थावराणि च सायं प्रातः सामासन्ध्यावृत्तो नमः सामासन्ध्यावृत्तो नमः चतुस्सागरपर्यन्तं देवश्लोको त्रोत्मपवित्रपाणसुमोत्रपाणसुमोस्तनन्ताय सहस्रमूर्तये सहस्रपादाक्ष चिरोर्बाहुवे सहस्रनाम्ने पुरुषार्थे सहस्रकुटिकारिणे नमः आकाशात्पृथिवीकारः श्रीकेशं श्रीकेशं भर्गत्यो नमः सर्वभेदेषु यत्पुण्यं सर्वतीर्थेषु यत्फलं तत्फलं परमाप्तवासनात् वास ಚೂರು ತೆಗಿರಿ ಸಾಕು ಆನ್ ಮಾಡಿಡದೆ ಇದ್ದಾರ ಪೂರ್ತಿ ಸ್ತಂಭೋತ್ಥವಾಯ ನಮಃ ಓಂ ಭೀಮಾಯ ನಮಃ
ಯಾರನ್ನು ಕುತ್ಕೊಂಡು ಚೂರ್ತಿ ನೋಡೋಕ್ಕಾಗಲ್ಲ. के लिए टूरिस्ट प्लेन को आलो करें. बेटी यस का है, किसी का घर नहीं छोड़ता. बोल भाई की क्या भाई चोरों में हिडन. हाउ टॉल इज दैट माउंटेन? ही सेड इट्स 14000 प्लस. ये 4 बजे होटल में आउंगी रे. इस ताई वगैरह अदर हिंदगडे. अदर हिंदगडे खड़े की थी. वाह, 10 आवर्स मार्कन हो गया रहला. ए पान में बैठनुस ने बैठनुस बोली बहना खोलने पूरा करनुस. Look at that mountain top, ice. Beautiful. Fantastic. Your mother went this way. This way, that hill. Yeah. That. Oh, that is the road there. Yeah. You can see the road, the track. Yeah. Oh, so she has to go down the valley, then go up. Go to the that top. Benny. Morning.